श्री दुर्गा सप्तशती। अथ देव्यपराधक्षमापन स्तोत्रम्। न मन्त्रं नो यन्त्रं तदपि न च जाने स्तुतिमहो, न चाहनं ध्यानं तदपि न च जाने स्तुतिकथाः। न जाने मुद्रासते तदपि न च जाने विलप्नं, परं जाने मातस्त्वन्दुसरणं क्लेशहरणं। विधेरज्ञानेन द्रविणविरहेणालस्तया विधेया शक्यत्वात् तव चरणयोर्याच्युतिरभूत्। तदेतत् क्षन्तव्यं जननी सकलो द्वारिणी शिवे। कुपुत्रो जायते क्वचिदपि कुमाता न भवति। पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरलाः, परं तेषां मध्ये विरलतरलोऽहं तव सुतः। मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे। कुपुत्रो जायते क्वचिदपि कुमाता न भवति। जगन्मातर्मातस्तव चरणसेवा न रचिता, न वादन्तदेवी द्रविणमपि भूयस्तव मया। तथापि त्वं स्नेहं मयि निरूपं यत्प्रकुरुषे। कुपुत्रो जायते क्वचिदपि कुमाता न भवति। परित्यक्ता देवा विविद्वित्सेवाकुलतया मया 85 तु व्यसि। इदानीं चेन मातस्तव यदि कृपा नापि भविता। निरालम्बो लम्बोदर जननीं कं यामि शरणम्। स्वपाको जल्पाको भवति मधुपाकोपं गिरा, निरातङ्को रङ्को विहरति चिरं कोटिकनैकः। तवार्पणे करणे विशति मनुवर्णे फलमिदं, जनः को जानिते जननी जपनीयं जपविधौ। चिताभस्मालेपो गरलमशनकं दिकं पटधरो, जटाधारी कण्ठे भुजङ्गपतिहारी पशुपतिः। कपाली भूतेशो भजति जगदीशैकपदवीं, भवानी तत्त्वत्पाणिग्रहण पारिपाटी फलमिदं। न मोक्षस्याकाङ्क्षा भवविभव वाञ्छापि च न मे, न विज्ञानापेक्षा शशिमुखी सुखेच्छापि न पुनः। अतस्तवां संयाचे जननी जननं यातुमं वै। मृडानि रुद्राणि शिव शिव भवानीति जपतः, नाराधितासि विधिना विविधोपचारैः। किं रुक्षचिन्तनपरैरन कृतं वचोभिः। श्यामे त्वमेव यदि किञ्चिन् मय्यनाथे, धत्से कृपामुचितमम्ब परं तवैव। आपत्सु मग्नः स्मरणं त्वदीयं करोमि दुर्गे। करुणार्णवेशी नैतच्छठ्ठत्वं मम भावयेथाः क्षुद्धातृषार्तजननीं स्मरन्ति। जगदम्ब विचित्रमत्र किं परिपूर्णा करुणास्ति चेन्मयि अपराधपरम्परावृत्तं न हि माता समुपेक्षते सुतम्। मत्समः पातकी नास्ति पापघनी त्वत्समानहि। एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु। इति श्रीशङ्कराचार्य विरचितं देव्यपराधक्षमापनस्तोत्रं सम्पूर्णम्। श्रीकुञ्जविहारी श्रीहरिदास।